मुखं करोति वाचालं पंगुं लंघयति गिरिं यत् कृपातमहं वंदे परमानंद माधवं नमो नमः प्रियांसः दर्शकाः प्रिय दर्शकाः पुनरागताः वयं वार्तावल्याः नवांकमादाय भवतां समक्षं अहमस्मि नीतीश भारद्वाजः स्वीयाभिवंदनं प्रकटयामि भवद्भ्यः सर्वेभ्यः अहं लता अपि अत्र भवतः सर्वान् दर्शकान् प्रति प्रणतिततिं निवेदयामि प्रिय वीक्षकाः अद्यत्वे वृक्षेषु पुरातनपत्राणि पतन्ति लतासु सुन्दराणि विविधानि कुसुमानि पुनः शोभयितुं प्रकृतिः उद्यता अस्ति प्रकृतेः सुन्दरतां वीक्ष्य पक्षिणां मधुकलरवः चित्ते आनन्दं जनयति सत्यं वदति तावत् अद्यतनं कार्यक्रममपि तथैव चित्ताकर्षकेण मधुरस्वरभूषितेन सुभाषितेन एव समारभामहे नयस्य विनयो मूलम् विनयः शास्त्रनिश्चयात् विनयस्येन्द्रियजयः तदियुक्तः शास्त्रमृच्छति नीति का मूल विनय है और शास्त्र में निश्चय होने से विनय की प्राप्ति होती है इसी तरह विनय का मूल इंद्रिय जय है और इंद्रिय जय की प्राप्ति तो शास्त्र ज्ञान ही प्राप्त कराता है The root of morality is humility and humility is achieved by having faith in the scriptures Similarly the root of humility is victory over the senses And only the knowledge of scriptures helps in attaining triumph over the senses. Shobhanam Subhashitam. Etadrishaihi Subhashitaihi Sviye Jeevane Asmabhihi Api Nityamhi Navata Anetavya. Darshakaha Agachantu. Idanim Agre Saramaha Prabhahivarta Prastuti Prabhage Jagatikan Ghatanakramancha Prastumaha. प्रधानमंत्री नरेन्द्र मोदी देशवासिनः प्रति पत्रं विलिख्य विकसित भारतस्य निर्माणार्थं जनानां परामर्शान् समर्थनं च अभियाचितवान् सः उक्तवान् यत् भवतां जीवने समायातं स्वीकारात्मकं परिवर्तनं हि गतानां दशवर्षाणाम् अस्माकं महती उपलब्धिः अस्ति प्रधानमंत्री नरेन्द्र मोदी जनसंपर्काभियानस्य अन्तर्गतं दक्षिण भारतस्य केरल तेलंगाना तमिलनाडु राज्येषु प्रचाराभियानं समारब्धवान् एतस्मिन् क्रमे प्रधानमंत्री तेलंगाना कर्णाटक राज्ययोः जनसभाः संबोधितवान् राष्ट्रपतिपदासीना द्रौपदी मुर्मू हैदराबादे स्थिते कान्हा शान्तिवनम् इत्यत्र विश्वाध्यात्मिक महोत्सवे सम्मिल्य संस्कृति मन्त्रालयेन अथ हार्टफुलनेस इति संस्था द्वारा आयोजिते चतुर्दिवसीयाध्यात्मिकता शिखर सम्मेलने सहभागितां समाचरितवती पञ्चदिवसार्थं भारत यात्रायाम् आगतः भूटान देशस्य प्रधानमंत्री शेरिंग टोपके इत्येषः राष्ट्रपति पदासीनां द्रौपदी मुर्मू वर्यां मिलितवान् नेतृद्वय मध्ये महत्वपूर्णेषु विषयेषु चर्चा समाचरिता ततः परं भूटान प्रधानमंत्री राजघाट स्थले महात्मा गांधी वर्यस्य समाधि स्थले श्रद्धा सुमनांसि अपि अर्पितवान् पेट्रोल डीजल इति शिलातैल भेदयोः रूप्यक द्वयस्य अपचितेः पश्चात् उपभोक्तृषु महान् मोदः दृष्टिङ्गतः परिवर्तितानि नवमूल्यानि प्रवर्तितानि जातानि राजस्थान प्रशासनेन तावत् इतोपि मूल्य प्रवर्धित करे प्रतिशत द्वयस्य अपचितिः कृता अस्ति मॉरिशस देशस्य पोर्ट लुइस इति स्थले भारतीय नौसेनायाः पोते सुजाता इत्यत्र एकं विशेष योगसत्रम् आयोजितं गतम् एतस्मिन् सत्रे भारतीय नौसेनायाः अथ मॉरिशस नेशनल कोस्ट गार्ड इत्येतस्य राष्ट्रीय तट रक्षक विभागस्य प्रायः 50 कर्मिणः सहभागितां समाचरितवन्तः अन्ताराष्ट्रिय क्रिकेट परिषदः प्रत्यग्रनिकष सम्बद्धे मानाङ्कने भारतीय कन्दुकक्षेपकः आर् अश्विन् इत्येषः जगतः शीर्ष कन्दुकक्षेपकः अस्ति संवृत्तः अपरत्र वेल्लकानां मानाङ्कने भारतीय दलनायकः रोहित शर्मा षष्ठे स्थाने राजते संस्कृतं नाम दैवी वाक् दर्शकाः अद्य वयं किमपि अद्भुतं विशिष्टं हि स्वीकृत्य आनीतवन्तः अपि जानाति सद्य एव जयपुरे अखिल भारतीय रूपक महोत्सवः आचरितं गतः दर्शकाः अद्यतनं वृत्तं तं रूपक महोत्सवं आधृत्य एव निर्मितमस्ति दर्शकैः सह वयमपि पश्यामः रूपक महोत्सव विशिष्टं हि वृत्तविशेषम् एतत् वस्त्रं करोतु भवतां
काव्यम दृश्यम श्रव्यम च इति द्विविधम् अथ यत्र च श्रवणम दर्शनम इति संभवति द्वयमपि तदुच्यते दृश्यम इति एतस्यैव नटैः अभिनयकारणात् अभिनेयम् नटादौ पात्रगत स्वरूपारोपात् च रूपकम् इति पदेन अपि भवति व्यवहारः समग्रतः रूपकं नाट्यम् अभिनेयं नाटकम् इत्येभिः नामभिः यत् सहृदय हृदयैः कीयते तदेव उच्यते सामान्यतः रूपकम् इति सन्तु लोके मनुष्या नाशं यान्तु प्रबुद्धा निखिलरिपुगणा तावत् अचिरमेव आयोजितं गतस्य विशिष्टस्य विंशस्य अखिल भारतीय रूपक महोत्सवस्य किमासीत् अस्ति च स्वरूपम् इति प्रथमतः उदीयात् प्रश्नः यदि योत्तरे वसन्तोत्सवस्य नामना प्रसिद्धोऽयम् उत्सवः कौमुदी महोत्सव नामना परिवर्तितम् अभवत् अनन्तरं नाट्योत्सव रूपेण अस्य आयोजनं भवति स्म संप्रति केंद्रीय विश्वविद्यालय स्तरं प्राप्य पुनः एतस्य अभिधानं यत् वर्तते अधुना नाट्य महोत्सव इति उच्यते वस्तुतः विशिष्टानां रूपकाणां विशिष्टाभिनय कौशल्यपुरस्सरं प्रतिपलं जातं प्रदर्शनं चतुर्दिवसीये विंशे अखिल भारतीय रूपक महोत्सवे जयपुर परिसरे अस्माकं केंद्रीय संस्कृत विश्वविद्यालयस्य परिसरान् परित्यज्य विहाय अतिरिच्य आदर्श महाविद्यालयाः त्रयः विश्वविद्यालयाः अन्ये त्रयः एवं षड्भ्यः संस्थाभ्यः छात्राः रूपकाणि प्रदर्शितवन्तः तानि रूपकाणि सर्वाण्यपि प्रतियोगिता दृष्ट्यापि उत्तमान्यासन् मनोरञ्जकानि आसन् तावत् विविधरूपकाणां प्रस्तुतिक्रमे बहुत्र वीरताख्यापनं दृष्टम् तस्य संकटस्य प्राणा संकटे पतिष्यन्ति कालभैरवान् कम्पया ममापि खड्ग कश्चन व्यलम् सहैव करुणा रसः अपि सहृदयैः कुशीलवैः अनुभावितः अपरत्र धर्मगतं भ्रष्टाचारं प्रति प्रहरणम् अपि अत्र रूपकप्रदर्शनक्रमे दरीदृष्टम् ॐ ऐं क्रीं अथ प्रतिपदम् इव एव कुशलाभिनय पुरस्सरं प्रहसनं तु सर्वैः अनुभूतमेव अथ प्रहसनं समेत्य सामाजिक विषयान् आधुनिकान् स्वीकृत्य अपि रूपक प्रदर्शनम् अत्र विशेषतः सिद्धं चित्ताकर्षकम् अत्र प्रभावोत्पादकं संगीत समायोजनं तु उपस्थितान् भाषेतर प्रयोक्तॄन् दर्शकान् अपि संस्कृत प्रियान् एव कारितवत् इति केन ननु नानुभूतं स्यात् वस्तुतः रूपकमहोत्सवस्य एतस्य वैशिष्ट्यं तु संस्कृतभाषां समेत्य आधुनिकभाषाणां यथावसरं सुप्रयोगः अपि अभिलक्षितः जातः अखिल भारतीय रूपक महोत्सवस्य उद्देश्यं वर्तते भारतीयतायाः
भारतीय संस्कृतेः भारतीय भाषाणां च प्रसारः प्रसारश्च एवं अखिल भारतीय रूपक महोत्सवस्य चरमं लक्ष्यं वर्तते शिक्षणं भारतीयतायाः भारतीय संस्कृतेश्च प्रचारः प्रसारश्च स्वात्माभिमानस्य सृष्टिश्च। नूनम् अखिल भारतीय स्तरीयाः रूपक महोत्सवाः ईदृशाः युगानुरूपत्वं स्वस्मिन् समाविशन्तः भाषाणां क्रमे संस्कृतं संततं सारयन्तः च भाषा संस्कृतिपरं गौरवम् अपि सम्पोषयन्तः सदैव वैशिष्ट्यं भजेरन् इति तु ध्रुवम्। नारायणदत्तमिश्र विहितं वृत्तं वार्तावली टीडी न्यूज। दर्शकाः, संस्कृत विदुषां गुरुणां यदा वार्ता भवति तदा तु को नु जानीयात् संस्कृताय संस्कृतस्य उत्कर्षाय च सदैव कर्मलग्नं केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिं प्रोफेसर श्रीनिवास वरखेड़ीवर्यं। दर्शकाः, कार्यक्रमस्य तृतीय प्रभागे विशिष्ट संवादाय अतिथित्वेन अस्ति समामन्त्रितः प्रोफेसर श्रीनिवास वरखेड़ीवर्यः। संस्कृत समुत्थान रतेषु संस्थानेषु अनन्यस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथितं कुलपतिवर्यं श्रीनिवास वरखेड़ीवर्यं वस्तुतः अहं सादरं नौमि, स्वागतं च करोमि अत्र भवतः महोदय वार्तावल्यां। नमस्करोमि, नमस्करोमि नारायणवर्य। अचिरादेव भव्यः दिव्यः च दीक्षान्त समारोहः केन्द्रीय संस्कृत विश्वविद्यालयस्य अनुष्ठितं गतः अस्ति। अहं ज्ञातुकामः यत् संस्कृताय वस्तुतः समर्पितः केन्द्रीय संस्कृत विश्वविद्यालयः यः, तस्य नूतनाः संस्कृतोपलब्धयः काः काः सन्ति इति अहं भवद्मुखादेव अत्र संस्कृतानुरागिभ्यः अहं ज्ञातुकामः। केन्द्रीयसंस्कृतविश्वविद्यालयस्य प्रथमदीक्षान्तसमारोहोऽयम् आसीत्। 50 वर्षेभ्यः राष्ट्रियसंस्कृतसंस्थानं संस्कृतक्षेत्रे संस्कृतविकासाय शास्त्रविकासाय कार्यं करोति। परन्तु वर्षत्रयात् प्राक् केन्द्रीयसंस्कृतविश्वविद्यालयत्वेन परिणमानानन्तरं काश्चन नूतन उपलब्धयः प्राप्ताः। तत्सर्वमपि प्रथमवारम् अस्माभिः प्रथमदीक्षान्तसमारोहे प्रजानां सविधे जनानां समाजे च उपस्थापितम्। अस्माकं गौरवस्य विषयः केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलाध्यक्षरूपेण प्रथमदीक्षान्तसमारोहेऽस्मिन् स्वयं राष्ट्रपतिमहोदया आह्वानम् अङ्गीकृत्य समायाता। एषा एव प्रथमोपलब्धिः। विशिष्य सा संस्कृतेनैव स्वभाषणस्य आरम्भं कृतवती, संस्कृतेनैव छात्राणाम् अभिवन्दनम् अभिवादनं च कृतवती, संस्कृतवाक्यानि उद्धृत्य कथं राष्ट्रविकासाय राष्ट्रनिर्माणाय संस्कृतम् अपेक्षितमित्यपि बलवत् प्रतिपादितवती। एषा प्रथमा उपलब्धिः। अस्मिन् समारोहे विशिष्य अस्माभिः आयुर्वेदविषये NCISM द्वारा आयुर्वेदगुरुकुलानाम् आरम्भाय कश्चन संवादः विहितः। तत्फलतः अस्माकं विश्वविद्यालयस्य सम्बद्धतां स्वीकृत्य 25 एतादृशाः महाविद्यालयाः आरप्स्यन्ते, यत्र संस्कृतछात्राः अपि प्रवेशं प्राप्य BAMS पदवीं प्राप्तुं शक्नुवन्ति। इदं प्राथम्येन बहुः कालात् अनन्तरम् एषा उपलब्धिः प्राप्ता। एवमेव भवतः प्रमोदाय स्यात् IKS इति यत् सर्वत्रापि इदानीं प्रसिद्धिम् आप्नोति, इण्डियन् नालेज् सिस्टम्, भारतविद्यानाम् अधिकृत्य भारतविद्याः अधिकृत्य ये प्रयासाः प्रचलन्ति, केन्द्रीयसर्वकारस्य IKS विभागेन सह अस्माकं सम्मतिपत्रं जातं, तत्रैव समारोहे जातम्। यद्वारा अस्माभिः संस्कृत छात्राः IIT संस्थासु, IIT छात्राः संस्कृतसंस्थासु यथा शोधकार्यं कुर्वन्ति तथा एकः उपक्रमः आरब्धः। विशिष्य संस्कृत नालेज् सिस्टम्स् इत्यस्य नूतनस्य
वयम् उपस्थापयितुम् इच्छामः नूतनस्य उपस्थापयितुम् इच्छामः ऐकेएस् इत्यत्र संस्कृतमूलाः इमाः भारतविद्याः भवन्ति अतः संस्कृतमूलविद्यारूपेण भारतविद्यानाम् उपक्रमः भारतविद्यानाम् उपस्थापनम् अपेक्षितमिति मे भाति अतः एतदपि अस्माभिः आरब्धमस्ति अचिरादेव अखिलभारतीयरूपकमहोत्सवः जयपुरपरिसरे नाम द्वादशपरिसरेषु अन्यतमः वर्तते जयपुरपरिसरः तत्र अनुष्ठितं गतः अहं ज्ञातुकामः यत् रूपकादीनां नाटकादीनां वस्तुतः माहात्म्यं तु भवति एव नाम समाजे अपि तत् महत्त्वम् अस्माभिः दरीद्रष्टुं शक्यते परन्तु छात्राणां दृष्ट्या कथमिव रूपकाणि तत्र उपकारकाणि भवन्ति इति नाम तत्र वस्तुतः एतादृशम् आयोजनं यद्भवति तस्य उद्देश्यं किम् इति भवान् कृपया ज्ञापयतु संस्कृतं केवलं शास्त्राय ज्ञानाय न भवति अपि तु प्रयोगाय भवति संस्कृतं भाषारूपेणापि संस्कृतं प्रयोक्तव्यं कलारूपेणापि संस्कृतं प्रयोक्तव्यं जयपुरे अस्माकं परिसरे बहुकालादनन्तरं प्रथमवारं रूपकमहोत्सवः अस्माभिराचरितः अस्मिन् रूपकमहोत्सवे अयं विशेषः आसीत् न केवलं संस्कृतरूपकाणि अभिनीतानि संस्कृतरूपकेषु इतरभारतीयभाषाणामपि प्रयोगः कृतः तथा प्राचीनकाले संस्कृतप्राकृतयोः प्रयोगः क्रियते स्म अधुना संस्कृतहिन्दी संस्कृतमराठी संस्कृततेलुगु संस्कृतकन्नड एवं रूपेण भाषाणां संस्कृतेन सह भारतीयभाषाणां प्रयोगः कृतः तेन कारणेन नानाभारतीयभाषाभिस्सह संस्कृतस्य यः सम्बन्धः सः दृढीकृतः अभूत् जनाः अपि रुचिमन्तः आसन् सामाजिकाः अपि एतानि रूपकाणि दृष्टवन्तः समाजेपि प्रचारः अभूत् अस्माकं छात्राः अपि संस्कृतनाटकानि अभिनेतुं कौशलं प्राप्तवन्तः एवं रूपेण छात्राणां समाजस्यापि महान् उपकारकः अयं महोत्सवः आसीत् इति अहं चिन्तयामि सत्यं वस्तुतः नाटकादीनां रूपकाणां वा मञ्चनं न केवलं भारते अपि तु नाम विदेशेषु अपि नाम बहु प्रशंसितं भवति इति अस्माभिः ज्ञातं यत् यदा नाम भवद्विश्वविद्यालयपक्षतः लण्डन् नगरे नाटकविशेषस्य प्रस्तुतिः नाम गते एव वर्षे नाम जाता तर्हि एतस्य नाम आयोजनस्य का योजना आसीत् नाम कदा भवान् एवं विचारितवान् यत् तत्र अपि संस्कृतनाटकादीनां प्रस्तुतिः नाम भवत्पक्षतः स्यात् इति किं साफल्यं च आप्तं भवता इति सर्वम् अनुभवम् अहं ज्ञातुकामः भारतस्य अमृतवर्षमहोत्सवप्रसङ्गे अस्माभिश्चिन्तितं विदेशेष्वपि अर्थात् भारतात् बहिरपि संस्कृतनाटकानां प्रयोगः स्यात् तत्र संस्कृति विकास परकया संस्थया सह सम्बन्धं कृतवान् तदानीं तत्रत्याः विशिष्य कलाविदः केचन माम् एवं उक्तवन्तः यत् पञ्चविंशतिवर्षेभ्यः लण्डन् नगरे संस्कृतनाटकानाम् अभिनयो न जातः अतः एतस्मिन् प्रसङ्गे अमृतमहोत्सवप्रसङ्गे वयम् एतत् कर्तुं शक्नुमः इति तैः सूचना दत्ता न केवलं लण्डन् नगरे अपि तु ऐर्लेण्ड् देशे लण्डन् नगरे एवम् इतरत्र क्वचित् एवं त्रयः प्रयोगाः अस्माकं गणेन कृताः भगवदज्जुकीयरूपकस्य विशिष्य प्रहसनस्य नाटकवचनं कृतं तत्र वस्तुतः जनाः अत्यन्तमेव वैदेशिकाः अपि सन्तुष्टाः जाताः रूपकदर्शनेन संस्कृतस्थितेः नाम भद्रीकरणं यथा भवेत् तत् विचार्य अहं ज्ञातुकामः यत् संस्कृताय किं किं नवीनं क्रियमाणमस्ति अथ नाम संस्कृतस्य अभ्युन्नतये वस्तुतः विदेशेषु अपि परिसरादीनां व्यवस्थापनम् उद्घाटनं वा भवेत् तदर्थमपि भवता मन्ये विचारितं स्यात् एवं संस्कृतलोकः वैश्विकः लोकः न केवलं भारते अपि तु भारतात् बहिरपि नैके वैदेशिकाः विद्वांसः भारतीयाश्च विश्वस्तरे ये वसन्ति तेपि संस्कृतम् इच्छन्ति तत्र अस्माकं निदर्शनं नाम यदा च अस्माकं विश्वविद्यालयस्य मुक्तस्वाध्यायपीठेन चत्वारिंशत् पाठ्यक्रमाः उद्घोषिताः षड्विंशतिराष्ट्रेभ्यः
पञ्चसहस्र छात्राः प्रवेशं स्वीकुर्वन् एतदेव अस्माकं पुरस्तात् एकं निदर्शनं भवति विश्वस्तरे संस्कृतस्य विषये कथम् आदरः स्वीकृतिः वर्तते तद्दृष्ट्या वैश्विकस्तरे आन्लैन् न केवलम् आन्लैन् माध्यमेन सद्यस्कमाध्यमेन अपि तु साक्षादपि संस्कृतस्य शास्त्राणाञ्च पठनपाठनेषु केन्द्रीयसंस्कृतविश्वविद्यालयस्य सम्बन्धः स्यात् इति दृष्ट्या अस्मिन् वर्षे अस्माभिः नेपालदेशमारभ्य एवमेव सिङ्गपूर् दुबै यूरोप् आस्ट्रेलिया इत्यादि खण्डेषु नानासंस्थानां माध्यमेन संस्कृतशास्त्राणां पठनपाठनार्थं सम्बन्धः स्थाप्यते ततः अपि छात्राः इदानीं भारतम् आगच्छन्ति विशेष्य केन्द्रीयसंस्कृत विश्वविद्यालयम् आगच्छन्ति अन्ताराष्ट्रीय योगकेन्द्रं किञ्चित् आरब्धं देवप्रयागे तत्र अपि वैदेशिकाः आगमिष्यन्ति वयमपि इतरेषु राष्ट्रेषु अपि अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य सम्बन्धद्वारा मारिशस् देशे अस्माभिः कृतमेव अस्ति दुबै देशे सम्बन्धः आरब्धः एवम् अन्येषु राष्ट्रेषु अपि अस्माकं विश्वविद्यालयस्य केन्द्रोद्घाटनाय प्रयासाः विधीयन्ते विशिष्य विकसितभारताय संस्कृतम् इति एकम् अभियानमेव स्वीकृत्य वयं प्रवृत्ताः यत्र संस्कृतछात्राः न केवलं संस्कृतक्षेत्रे पाठनक्षेत्रे शोधनक्षेत्रे अपि तु इतरेषु अपि क्षेत्रेषु यथा दूरदर्शने यथा च मनोरञ्जनक्षेत्रे चलच्चित्रक्षेत्रे वैद्यके अन्यासु वृत्तिषु अपि संस्कृतछात्राः कौशलं प्राप्य कार्यं कुर्युः संस्कृतस्य प्रभावः सर्वत्र भवेदित्येव आशयः अस्माभिः नानाकार्यक्रमाः क्रियन्ते विशिष्य विधिविषयेपि अस्माभिः अस्मिन् विषये अस्मिन् वर्षे एल् एल् बि कार्यक्रमः संस्कृतछात्राणां कृते आरप्स्यते अर्थात् केन्द्रीयसंस्कृतविश्वविद्यालयः केवलं संस्कृतमात्रं न पाठयति अपि तु बहुषेकविश्वविद्यालयरूपेण संस्कृतमाध्यमेन संस्कृतमूलग्रन्थेषु विद्यमानान् विषयान् अन्यक्षेत्रेषु अपि प्रसारयितुं शिक्षाकार्यक्रमान् सम्पादयति इति अयं विशेषः अस्तु महोदय भवादृशानां कुलपतिवर्याणां विचारान् ज्ञायं ज्ञायं ध्यायं ध्यायं च मन्ये अस्मदीयदर्शकाः उपकृताः भवेयुः तेपि संस्कृतक्षेत्रे अधिकाधिक प्रवेशार्थं नाम प्रेरिताः भवेयुः इति अहं नाम उद्भावयामि तावत् भवता अस्मदर्थं वार्तावल्यर्थं समयः अभिकल्पितः तदर्थम् अहं वार्तावलीपक्षतः अत्र भवते बहुशः धन्यवादान् ज्ञापयामि नमो नमः वार्तावल्याः भवतां सर्वेषां कृते वीक्षकाणां कृते मम धन्यवादाः वार्तावलीद्वारा संस्कृतस्य सुगन्धः गृहं गृहं प्रविशति इति महते प्रमोदाय धन्यवादः अनुगृहीतः स्मः नूनं हि संस्कृतं प्रति गुरुवर्यस्य विचारान् श्रुत्वा अस्माभिः सह दर्शकाः अपि लाभान्विताः भवेयुः तथैव अस्तु अधुना संस्कृतेन सम्बद्धं सङ्गीतशास्त्रं स्मरामि अहो अवगतं न तु सङ्गीतशास्त्रं परं संस्कृतसङ्गीतनिर्झरीं स्मरति सम्यक् अवगतं तर्हि अविलम्बं प्रस्तुमः मनोहरं सुमधुरं कर्णप्रियं च प्रभागं सङ्गीतनिर्झरीम् इति या सृष्टिः स्रष्टुराद्या वहति विधिभूतं यामाहुः सर्वबीजा प्रकृतिरिति यया प्राणिनः प्राणवन्तः प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्न ताभिरष्टाभिरीशः
संगीते एव निमग्नाः निरीक्षकाः अद्यतने कार्यक्रमे अत्रैव विरामं संघोषयामः आगामिनं अंकं प्रस्तोतुं नवं च समानेतुं भवतां प्रतिक्रियाः निवेदयामः अतः अधोलिखिते संदेशे स्वीय प्रतिक्रियाः अवश्यं प्रेषयन्तु भवन्तः तावत् कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः नमस्कारः।